पलासपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ॐ ह्रं ह्रीं ह्रौं सः केतवे नमः। पलासपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ॐ ह्रं ह्रीं ह्रौं सः केतवे नमः। पलासपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ॐ ह्रं ह्रीं ह्रौं सः केतवे नमः। पलासपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ॐ ह्रं ह्रीं ह्रौं सः केतवे नमः। पलासपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ॐ ह्रं ह्रीं ह्रौं सः केतवे नमः। पलासपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ॐ ह्रं ह्रीं ह्रौं सः केतवे नमः। पलासपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। ॐ ह्रं ह्रीं ह्रौं सः केतवे नमः।